सर्वात्मकं सर्वजगत्स्वरूपं सर्वज्ञं सज्जनवारयातं नमामि नित्यं कमलाकलक्तं लक्ष्मीनारायणाभ्यां नमः आदिसात्मजाय सकलसकले प्रपदङ्गाय वसोरे रक्तादालक्तकाङ्का प्रभुमङ्गले लोचनं चन्द्ररेखा मौलोचर्ममुखमन्दस्मितसकलमयं यस्य देवस्य सर्वभूतानां कुलायो भक्तयेत्रीं पुण्डरीकानि समुद्रस्य गृहायिमे पुष्पाणि प्लान्तो स्वस्ते स्वस्तो प्रियन्तां प्रियाप्ति घोराणि सामिन्दो महामानि सामिन्दो प्रियया सामिन्दो वर्धन्तांसुराणि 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 देवावन्तनाय विष्णुर्विचक्रमे कुलव्या सप्तदामभिः नमो नमस्य भागं सुरे विचक्रमे विष्णुर्गोपाधाभ्यः तत्त्वानि धारेण कर्माणि वस्तधियतो व्रतानि वस्पते निमलसे जस्गा परमं पदकं तदा पश्यन्ति सूरयः देवचक्षणादुर्मयेन्द्रा सामवन्यवो जाक्रमां तस्समिन्धते विष्णोर्यत् परमं नरो त्रिविणोदाचरणस्य प्रियं वेदवदे विषण्णो त्रिविणोदारासे दीर्घमायो सविता पश्चात्तात् सविता पुरस्तात् सवितो अधरात्तात् सवितो उदरात्तात् सवितान सर्वत सर्वमाद्यं सर्वदामोरादां दीर्घमायो नमो भवति जायमानोऽह्नान् केतुर्षसा मेश्चक्रे भागं देवेभ्यो भवत्या प्रवृत्तो इन्द्रो रुद्रस्वा स्वस्तिना पोषा विश्ववेदा ओम स्वस्ति प्रवन्तो प्रवन्तो ओम स्वस्ति प्रवन्तो प्रवन्तो ओम स्वस्ति प्रवन्तो प्रवन्तो अभ्यास्म अभ्येन सत्यामि तन्ते मणितनयिनो देवानां मुखादित्रे नित्यानां तिक्रे नवनानि अध्याये वदवीर्ये श्लोकेषु विदस्यते अद्दामृते समृद्धि अद्दामृते समृद्धि अद्दामृते समृद्धि वक्तायुद्धस्तु पुनर्विवक्तायस्वं भवतु नित्यं नारायणयिष्ये
గోదా కళ్యాణ మహోత్సవ సమయంలో భక్తులు వంశపారంపర్యం ముప్పాల బాలనారాయణ నాయుడు గారు, ముప్పాల వెంకటకృష్ణారావు, ముప్పాల ఆంజనేయుడు గారు, ఆలయ ఈవో ఎదురాజు గారు మనవలు, అలాగే ఆలయ ఈవో మనవలు మనవరాళ్ళు, ఆలయ ఈవో గారు సురేష్ నాయుడు గారు స్వామివారి భక్తవర్గ సమర్పించిన నూతన భద్ర కర్తవ్యం వైద్యులు योगे योगे नमस्तरं वाजे वाजे अवामे सखायमिन्द्रमोदये प्रदोर्वन्नो अमृताभिधानमसि गावत्सुरभियो नित्यं गावो गुकुलयन्दिया गावप्रतिष्ठा भूतानां गावस्वस्तिनिरं महतो सर्वेषामपि गावश्चरणमुष्यते भागदेये नैवैनं प्रणयते रामनामशयकृतवेद रामनो वै सर्वा देवता सर्वाभिदेवैनं देवता विकृतये यावदेव वै देवतास्ता सर्वामेव विदिब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यान्नास्त्रिलिङ्गे देवाय देवता प्रणामे हर्याभ्यामनताय सर्वस्वमोदरात्मवन्दमहात्मवदर्पश्चाद्वे सर्वस्विद्ये सर्वमेव देवाप्नोति सर्वविद्ये अन्याय सर्वविद्ये ऐश्वर्यं अभिशोषानो दुषानो कृतप्रलीला कृतप्रलीलो कृतामणि कृतप्रलीकृता योजनेति कृतयोजनेति कृता यदि कृतं वेत्वा वेत्वा मधु अवचारो चारव्यं गव्यं विना विजया यमपुरमि अभिरक्षता रक्षता यममिदेवं सोऽविश्वेन कृतन्निक्मा सुयज्ञान्यदिनाय देवा आयुक्ताग्ने अभिशोषाणो कृतप्रणीतो श्रियोनिदेवी मेत्वामतिजारिगम्यं विदेवमुदरक्षता सर्वेषां विष्णुर्विष्णुः सर्वेषां सर्वेषां विष्णुर्विष्णुः सर्वेषां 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 परमः परमो माता अम्बो अम्बो संदेशो अभिज्ञानं कैक्रिया धर्मना अवाया बिया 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 अम्बो अभिर्योनिङ्गैकृतात् धर्मना హెచ్చరిక ఇక వెళ్ళిపోమ్మా నువ్వు ఉండు తర్వాత గోష్ఠి
देवेशस्य महोत्सवे जनपदान् सेवार्थमाकस्यताम् सकलार्थवेदनीयां राज्यां गुरूणां गुणां श्रीमद्रामनिवासिनां परिमपूर्णकं संसायिनाम् आशीर्वादमहं करोमि दिशान् सब्रह्मघोषान् वयं सब्रह्मघोषे भवतु सराजा सार्वभौमो भवतु सराजा चित्रान्न परिमित आयुरारोग्य ऐश्वर्याचार्यवान् भवतु सराजा साकाशवकाश तेजोराश प्रकाशवान् भवतु सराजा आतर वितर सुतर महातर तलातर रसातर बातार गोर्भ वस्तु महर्जन सत्य सत्यपद हरिपद सुरपद ब्रह्मपदारि समस्त भवन व्याप्ति सर्वान् भवतु सराजा समस्त देश स्थापित देश तत्व भवतु आश्रम लोक निश नौषध नापाक जनक दिलीप रघुवाद संत मानदाता हियादि दुर्जमार भरत भगीरथ पुरु पुरुर्व प्रभुते सदर चरित्रवान् भवतु सराजा अंग वंश कलिक गंगर टेंकर गांधार काश्मीर कांबोज द्रविड़ मग मानव मानव सुमल पुरस्कार केरल केकीय पांच पांचाल प्रमुख भाग्यो मकुट मणिघन वीर सिंहासन